CIET NCERT द्वारा प्रस्तुतमस्ति सप्तम कक्षायाः संस्कृतध्वनि पाठ्यपुस्तकं दीपकम्। दशमः पाठः। पाठस्य नाम अस्ति दशमः कः। पृष्ठसङ्ख्या 400। अस्य पृष्ठस्य दक्षिणभागे एकं QR कोड् अस्ति। तत्र QR कोड् मध्ये पाठसम्बद्धाम् अन्यां सामग्रीं प्राप्नुमः। अत्र पृष्ठे बहूनि चित्राणि सन्ति। कक्षायाः चित्रमस्ति। अत्र एकः शिक्षकः छात्रैः सह वार्तालापं करोति। छात्राः च औत्सुक्येन तं पृच्छन्ति। शिक्षकः वदति, अयि भोः, गतसप्ताहे संस्कृत ओलम्पियाड् परीक्षा अभवत्। तत्र के भागं गृहीतवन्तः? एका बालिका पृच्छति, महोदय, वयं सर्वे भागं गृहीतवन्तः। द्वितीये चित्रे शिक्षकः पृच्छति, तत्र कः प्रथमं स्थानं प्राप्तवान्? छात्रः वदति, महोदय, विद्याधरः प्रथमं स्थानं प्राप्तवान्। अपरस्मिन् चित्रे शिक्षकः वदति, अभिनन्दनम् अभिनन्दनम्। तर्हि द्वितीयः कः? छात्रः वदति, महोदय, सा प्रीतिः। शिक्षकः वदति, अरे, बहु सुन्दरं, तस्याः अपि अभिनन्दनं। तर्हि तृतीये स्थाने कः का वा अस्ति? छात्रः वदति, महोदय, तृतीयं स्थानं हेमलता प्राप्तवती। पृष्ठसङ्ख्या 75। अत्रापि शिक्षक-छात्राणां मध्ये संवादः वर्तते। 3 चित्राणि सन्ति। प्रथमं शिक्षकः वदति, अस्तु, तस्याः अपि अभिनन्दनम्। अन्ये केऽपि किमपि स्थानं प्राप्तवन्तः किम्? एका बालिका वदति, महोदय, अहं 5मी अस्मि। एकः बालकः वदति, महोदय, अहं 4थः अस्मि। अन्या वदति, महोदय, अहं 9मी अस्मि। शिक्षकः पृच्छति, अहो, उत्तमम्, भवद्भ्यः सर्वेभ्यः आशीर्वादाः। तर्हि दशमः को अस्ति भो? एकः बालकः वदति, दशमस्य विषये वयं न जानीमः श्रीमन्। शिक्षकः वदति, चिन्ता मास्तु, वयम् अद्य दशमस्य विषये एकां कथां पठामः। पृष्ठसङ्ख्या 600। अत्र एकं चित्रमस्ति। नदी वर्तते। नद्यां च केचन बालकाः स्नानं कुर्वन्ति, जलविहारं कुर्वन्ति, प्रसन्नाः च सन्ति। नद्याः पृष्ठभागे गृहाणि सन्ति, कानिचन वृक्षाणि च सन्ति। एकदा 10 बालकाः स्नानाय नदीम् अगच्छन्। ते नदीजले चिरं स्नानम् अकुर्वन्। ततः ते तीर्त्वा पारङ्गताः। तदा तेषां नायकः अपृच्छत्, अपि सर्वे बालकाः नदीम् उत्तीर्णाः? तदा कश्चित् बालकः सर्वान् पङ्क्तौ स्थापयित्वा अगणयत्, 1 2 3 4 5 6 7 8 9 इति। सः आत्मानं न अगणयत्। अतः स अवदत्, अरे, वयं 9 एव स्मः भो, दशमः नास्ति। अपरापि बालकः पुनः आत्मानं त्यक्त्वा अन्यान् बालकान् अगणयत्। तदापि 9 एव आसन्। अतः ते निश्चयम् अकुर्वन् यत् दशमः नद्यां मग्नः। ते विषण्णाः तूष्णीम् अतिष्ठन्। पृष्ठसङ्ख्या 77। तदा कश्चित् पथिकः तत्र आगच्छत्। सः तान् बालकान् दुःखितान् दृष्ट्वा अपृच्छत्, अयि बालकाः, युष्माकं दुःखस्य कारणं किम्? बालकानां नायकः अकथयत्, वयं 10 बालकाः स्नातुम् आगताः। इदानीं 9 एव स्मः, एकां नद्यां मग्नः इति। पथिकः तान् अगणयत्। तत्र 10 बालकाः तु आसन्। सः नायकम् आदिशत्, त्वं बालकान् गणय। सः 9 बालकान् एव अगणयत्। तदा पथिकः अवदत्,
दशमः त्वमसि इति। तच्छ्रुत्वा सर्वे प्रहृष्टाः भूत्वा अकथयन्, रिपीट्, अकथयन्, दशमः प्राप्तः इति। ततः सर्वे मिलित्वा आनन्देन गृहम् अगच्छन्। पृष्ठे एकं चित्रं वर्तते। चित्रे एकः बालकः सर्वान् बालकान् एकैकशः गणयति। तस्य पार्श्वभागे एकः पथिकः अपि बालकान् गणयति। पृष्ठसङ्ख्या 800। वयं शब्दार्थान् जानीमः। शब्दः, अर्थः, हिन्दी, इंग्लिश, मातृभाषया अर्थं लिखन्तु। तीर्त्वा, सन्तरणं कृत्वा, तैरकर, हैविंग स्वम, स्नानाय, स्नान निमित्तं, नहाने के लिए, फॉर बेदिंग, चिरम, बहुकाल पर्यन्तं, देर तक, फॉर अ लॉन्ग टाइम, उत्तीर्णाः, पारंगताः, पार हुए, क्रॉस्ड ओवर, अपरः, अन्यः, दूसरा, अनदर, स्वम, आत्मानं, स्वयं को, वन सेल्फ, मग्नः, विलीनः, डूब गया, ड्राउंड, विषण्णाः, खिन्नाः, दुखी हुए, सैडन्ड, तूष्णीम, निःशब्दम, मौन, साइलेंट, पथिकः, मार्गगंता, यात्री, ट्रैवलर, अगणयत, गणनां कृतवान्, गिना, काउंटेड, प्रहृष्टाः, आनन्दिताः, प्रसन्न, डिलाइटेड, कतमः, कियत् संख्यात्मकः, कौन सा, विच वन। अत्र मातृभाषया अर्थं लिखन्तु। रिक्तस्थानमस्ति। अत्र शब्दानाम् अर्थं स्वस्वमातृभाषया लिखन्तु। एका मञ्जूषा अधोभागे वर्तते। अत्र इदम् अवधेयम्। संख्यावाचक शब्दानां पूर्णार्थे प्रथमः, द्वितीयः, तृतीयः इत्यादि शब्दाः भवन्ति। यथा एकं पूर्णार्थे प्रथमः अथवा प्रथमा अथवा प्रथमं, द्वे पूर्णार्थे द्वितीयः अथवा द्वितीया अथवा द्वितीयं, त्रीणि पूर्णार्थे तृतीयः अथवा तृतीया अथवा तृतीयम् इत्यादयः। वयम् अभ्यासं कुर्मः। रिपीट। प्रश्नसङ्ख्या 1। कोष्ठकात् समीचीनम् उत्तरं चित्वा लिखन्तु। कति बालकाः स्नातुं गताः? कोष्ठके लिखितमस्ति 5, 12, 10। कतमः बालकः नद्यां मग्नः इति निश्चयम् अकुर्वन्? कोष्ठके प्रथमः, दशमः, पञ्चमः। पृष्ठसङ्ख्या 900। दशमः कः आसीत्? कोष्ठके नायकः, पथिकः, नदी। कः सम्यक् रूपेण बालकान् गणितवान्? कोष्ठके नायकः, पथिकः, बालकः। बालकाः कां तीर्त्वा पारङ्गताः? कोष्ठके पुष्करणीं, समुद्रं, नदीम्। अत्र एकम् उचितम् उत्तरं चित्वा लिखन्तु। प्रश्नसङ्ख्या 2। पाठस्य आधारेण एकवाक्येन प्रश्नानाम् उत्तराणि लिखन्तु। 10 बालकाः किमर्थं नदीम् अगच्छन्? नायकः किम् अपृच्छत्? बालकाः स्नानाय कुत्र अगच्छन्? बालकाः किं निश्चयम् अकुर्वन्? बालकाः कथं गृहम् अगच्छन्? प्रश्नसङ्ख्या 3। पट्टिकातः उचितं विशेषणपदं योजयित्वा वाक्यानि रचयन्तु। अत्र हस्तस्य चित्रमस्ति। तस्य अङ्गुलिभ्यः तस्य अङ्गुलीषु पदानि लिखितानि सन्ति। यथा प्रथमे अङ्गुष्ठः, द्वितीये तर्जनी, तृतीया मध्यमा, चतुर्थी अनामिका, पञ्चमा कनिष्ठिका। अत्र एका मञ्जूषा प्रदत्ता अस्ति। प्रथमा, द्वितीया, तृतीया, चतुर्थी, पञ्चमी। पञ्चमी कनिष्ठिका। करे
रिक्तस्थानम् अङ्गुली भवति तर्जनी। ख अनामिका रिक्तस्थानम् अङ्गुलिः भवति। ग करे रिक्तस्थानम् अङ्गुलिः भवति अङ्गुष्ठः। घ कनिष्ठिका रिक्तस्थानम् अङ्गुलिः भवति। ङ करे रिक्तस्थानम् अङ्गुलिः भवति मध्यमा। अत्र रिक्तस्थाने मञ्जूषातः पदं चित्वा लिखन्तु। पृष्ठसङ्ख्या 10-100। प्रश्नसङ्ख्या 4। पट्टिकां दृष्ट्वा प्रश्नानाम् उत्तराणि लिखन्तु। अत्र पार्श्वभागे एकं चित्रमस्ति इन्द्रधनुषः। तत्र 7 रङ्गाणि वर्तन्ते। मञ्जूषायां लिखितमस्ति सप्ताह प्रथमः दिवसः रविवासरः, द्वितीयः दिवसः सोमवासरः, तृतीयः दिवसः मङ्गलवासरः, चतुर्थः दिवसः बुधवासरः, पञ्चमः दिवसः गुरुवासरः, षष्ठः दिवसः शुक्रवासरः, सप्तमः दिवसः शनिवासरः। क सप्ताहस्य प्रथमः दिवसः कः? रिक्तस्थानं। ख सप्ताहस्य कतमः दिवसः रविवासरः अस्ति? ग सप्ताहस्य षष्ठः दिवसः कः? घ सप्ताहस्य कतमः दिवसः शनिवासरः अस्ति? रिक्तस्थानं। ङ सप्ताहस्य अन्तिमः दिवसः कः अस्ति? रिक्तस्थानं। रिक्तस्थानेषु मञ्जूषातः दृष्ट्वा एकम् उचितं पदं लिखन्तु। प्रश्नसङ्ख्या 5। वाटिकां दृष्ट्वा प्रश्नानाम् उत्तराणि लिखन्तु। वाटिकायाः चित्रमस्ति, पुष्पाणि सन्ति। पुष्पेषु भारतीयमासानां लेखनमस्ति। प्रकरणमस्ति भारतीय 12 मासाः, यथा चैत्रः, वैशाखः, ज्येष्ठः, आषाढः, श्रावणः, भाद्रपदः, आश्विनः, कार्तिकः, मार्गशीर्षः, पौषः, माघः, फाल्गुनः। प्रश्नः क मासेषु पञ्चमः मासः कः? रिक्तस्थानं। ख मार्गशीर्षः कतमः मासः अस्ति? रिक्तस्थानं। ग मासेषु दशमः मासः कः? रिक्तस्थानं। पृष्ठसङ्ख्या 11-100। घ कार्तिकः कतमः मासः अस्ति? रिक्तस्थानं। ङ मासेषु अन्तिमः मासः कः? अग्रे रिक्तस्थानं। रिक्तस्थाने 12 मासान् दृष्ट्वा नामानि लिखन्तु। प्रश्नसङ्ख्या 6। मञ्जूषां पश्यन्तु, उत्तरं लिखन्तु। अत्र एका मञ्जूषा प्रदत्ता अस्ति पट्टिकारूपेण। पट्टिकासु आङ्ग्लमासानां नामानि सन्ति, यथा जनवरी मासः, फरवरी मासः, मार्च मासः, अप्रैल मासः, मे मासः, जून मासः, जुलै मासः, अगस्त मासः, सितंबर मासः, अक्टूबर मासः, नवंबर मासः, दिसंबर मासः। प्रश्नः क आङ्ग्लमासेषु दशमः मासः? रिक्तस्थानं। ख फरवरी मासः रिक्तस्थानं मासः अस्ति। ग आङ्ग्लमासेषु अष्टमः मासः रिक्तस्थानं। घ सितंबर मासः रिक्तस्थानं मासः अस्ति। ङ आङ्ग्लमासेषु अन्तिमः मासः रिक्तस्थानेषु उचितं मासनाम लिखित्वा उत्तराणि पूरयन्तु। प्रश्नसङ्ख्या 7। अधोलिखिते गद्यांशे अङ्कानां स्थाने संख्यावाचकशब्दान् लिखन्तु। यथा एकम् उदाहरणं दत्तमस्ति, पाठशाला, एका पाठशाला। अग्रे रिक्तस्थानं कोष्ठके संख्या लिखितमस्ति, एकं। पाठशाला अस्ति, तत्र रिक्तस्थानं कोष्ठके 3 अध्यापकाः सन्ति। साहित्यकक्षायां रिक्तस्थानं कोष्ठके 20 छात्राः सन्ति। एकस्मिन् दिने
रिक्तस्थानं कोष्ठके संख्या 1। निरीक्षकः आगतवान्। तस्मिन् दिने साहित्यकक्षायां रिक्तस्थानं कोष्ठके 15। छात्राः उपस्थिताः। रिक्तस्थानं कोष्ठके 5 अनुपस्थिताः। निरीक्षकः रिक्तस्थानं कोष्ठके 10 शब्दान् लेखितुम् उक्तवान्। रिक्तस्थानं कोष्ठके 2 छात्रौ रिक्तस्थानं 7 शब्दान् सम्यक् लिखितवन्तौ। रिक्तस्थानं 1 छात्रः सर्वान् अपि रिक्तस्थानं 10 शब्दान् सम्यक् लिखितवान्। अवशिष्टाः रिक्तस्थानं 12 छात्राः रिक्तस्थानं 9 शब्दान् सम्यक् लिखितवन्तः। अत्र रिक्तस्थानेषु उचितं संख्यापदं लेखनीयमस्ति। संख्या च कोष्ठके उल्लिखितं वर्तते। पृष्ठसंख्या 12 योग्यता विस्तरः। 1 संख्येयशब्दाः। संख्या पूरणशब्दाः। पुल्लिङ्गः स्त्रीलिङ्गः नपुंसकलिङ्गः। 1 प्रथमः। 1 प्रथमा। 1 प्रथमम्। 1 2 द्वितीयः। 2 द्वितीया। 2 द्वितीयं। 2 त्रीणि। 3 तृतीयः। 3 तृतीया। 3 तृतीयं। 3 चत्वारि। 4 चतुर्थः। 4थः। चतुर्थी। चार्थी। चतुर्थं। चार्थं। 5 पञ्चमः। 5 पञ्चमी। 5मी। पञ्चमं। 5 6 षष्ठः। 6ठः। षष्ठी। 6ठी। षष्ठं। 6ठं। 7 सप्तमः। 7मः। सप्तमी। 7मी। सप्तमं। 7मम्। 8 अष्टमः। 8मः। अष्टमी। 8मी। अष्टमं। 8मम्। 9 नवमः। 9मः। नवमी। 9मी। नवमं। 9मम्। 10 दशमः। 10मः। दशमी। 10मी। दशमं। 10मम्। 11 एकादशः। 11शः। एकादशी। 11शी। एकादशं। 11शं। 12 द्वादशः। 12शः। द्वादशी। 12शी। द्वादशं। 12शं। 13 त्रयोदशः। 13शः। त्रयोदशी। 13शी। त्रयोदशं। 13शं। रिपीट 14 चतुर्दशः। 14शः। चतुर्दशी। 14शी। चतुर्दशं। 14शं। 15 पञ्चदशः। 15शः। पञ्चदशी। 15शी। पञ्चदशं। 15शं। षोडश 16 षोडशः। 16शः। षोडशी। 16शी। षोडशं। 16शं। 17 सप्तदशः। 17शः। सप्तदशी। 17शी। सप्तदशं। 17शं। 18 अष्टादशः। 18शः। अष्टादशी। 18शी। अष्टादशं। 18शं। 19 19शः। 19शी। 19शी।
नवदशम् 19 शम् विंशतिः विंशः 20 शः विंशी 20 शी विंशम् 20 शम्। अत्र एकत्र संस्कृतपदानि लिखितानि सन्ति संख्यानां कृते। तेषां पुल्लिङ्गरूपं स्त्रीलिङ्गरूपं नपुंसकलिङ्गरूपमपि अस्ति। अत्र तेषां लिङ्गवत् रूपाणां निर्माणं कथमस्ति इत्यपि उल्लिखितः वर्तते, यथा एकमः एकमा एकमम। अत्र संरचना अनेन प्रदर्शितमस्ति। अत्र संख्यानां संस्कृतपदानि लिखितानि वर्तते एकत्र तु। एकत्र संख्या लिखिता वर्तते। संख्यानां संरचना संस्कृते कथं भवति इति वर्णिष्यते। यथा प्रथमः एकमः, एक इति प्रथम, अग्रे मः इति पुल्लिङ्ग कृते अस्ति। अपरत्र एकमा अर्थात् प्रथमा इति मा इति पदं स्त्रीलिङ्गे आयाति। अपरत्र नपुंसकलिङ्गे वर्तते प्रथमम् अर्थात् एकमम्। अन्तिमं मम पदम् इति अस्ति इति नपुंसकलिङ्ग कृते आयाति। इतिवत् सर्वेषु संख्यापदेषु लिङ्गरूपाणि योज्यन्ते। द्वे संख्या एकतः शतपर्यन्तम्। एक एकं दो द्वे तीन त्रीणि चार चत्वारि पाँच पञ्च छे षट् सात सप्त आठ अष्ट नौ नव दस दश 11 एकादश 12 द्वादश 13 त्रयोदश 14 चतुर्दश 15 पञ्चदश 16 षोडश 17 सप्तदश 18 अष्टादश 19 नवदश 20 विंशतिः 21 एकविंशतिः 22 द्वाविंशतिः 23 त्रयोविंशतिः 24 चतुर्विंशतिः 25 पञ्चविंशतिः 26 षड्विंशतिः 27 सप्तविंशतिः 28 अष्टाविंशतिः 29 नवविंशतिः 30 त्रिंशत् 31 एकत्रिंशत् 32 द्वात्रिंशत् 33 त्रयस्त्रिंशत् 34 चतुस्त्रिंशत् 35 पञ्चत्रिंशत् 36 षड्त्रिंशत् 37 सप्तत्रिंशत् 38 अष्टत्रिंशत् 29 नवत्रिंशत् 40 चत्वारिंशत् 41 एकचत्वारिंशत् 42 द्विचत्वारिंशत् 43 त्रिचत्वारिंशत् 44 चतुश्चत्वारिंशत् 45 पञ्चचत्वारिंशत् 46 षड्चत्वारिंशत् 47 सप्तचत्वारिंशत् 48 अष्टचत्वारिंशत् 49 नवचत्वारिंशत् 50 पञ्चाशत् 51 एकपञ्चाशत् 52 द्विपञ्चाशत् 53 त्रिपञ्चाशत् 54 चतुःपञ्चाशत् 55 पञ्चपञ्चाशत् 56 षट्पञ्चाशत् 57 सप्तपञ्चाशत् 58 अष्टपञ्चाशत् 59 नवपञ्चाशत् 60 षष्टिः 61 एकषष्टिः 62 द्विषष्टिः 63 त्रिषष्टिः 64 चतुष्षष्टिः 65 पञ्चषष्टिः 66 षट्षष्टिः 67 सप्तषष्टिः 68 अष्टषष्टिः 69 नवषष्टिः 70 सप्ततिः 71 एकसप्ततिः 72 द्विसप्ततिः 73 त्रिसप्ततिः 74 चतुस्सप्ततिः 75 पञ्चसप्ततिः 76 षट्सप्ततिः 77 सप्तसप्ततिः 78 अष्टसप्ततिः 79 नवसप्ततिः 80 अशीतिः 81 एकाशीतिः 82 द्व्यशीतिः 83 त्रयशीतिः 84 चतुरशीतिः 85 पञ्चाशीतिः 86
षडशीतिः 87 सप्ताशीतिः 88 अष्टाशीतिः 89 नवाशीतिः 90 नवति 91 एकनवतिः 92 द्विनवतिः 93 त्रिनवतिः 94 चतुर्नवतिः 95 पंचनवतिः 96 षण्णवतिः 97 सप्तनवतिः 98 अष्टनवतिः 99 नवनवतिः 100 शतम् पृष्ठसङ्ख्या 14 अत्र दक्षिणभागे एकं गणेशस्य चित्रमस्ति। गणेशस्य एकस्मिन् हस्ते कमलपुष्पमस्ति, अपरस्मिन् हस्ते पाशः वर्तते। नेत्रयोः सजलयोः स्तः। एकस्मिन् हस्ते मोदकः वर्तते, अपरः हस्तः च आशीर्वादमुद्रायां वर्तते। त्रीणि सङ्कटनाशनं श्रीगणेशस्तोत्रं पठन्तु गायन्तु च। प्रणम्य शिरसा देवं गौरीपुत्रविनायकं भक्तावासं स्मरे नित्यं मायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्। परियोजनाकार्यम् एकं पाठ्यपुस्तकस्य पाठानुक्रमणिकां दृष्ट्वा प्रथमपाठतः दशमपाठपर्यन्तं पूर्णप्रत्यान्तशब्दैः क्रमशः पाठानां नामानि लिखन्तु। 2 सारिण्यां विद्यमानानां संख्यापदानाम् अभ्यासं कुर्वन्तु। संख्या पुल्लिङ्गं, स्त्रीलिङ्गं, नपुंसकलिङ्गम्। 1 एकः, एका, एकं। 2 द्वौ, द्वे, द्वे। 3 त्रयः, तिस्रः, त्रीणि। 4 चत्वारः, चतस्रः, चत्वारि। 5 पञ्च, पञ्च, पञ्च। पञ्चतः आरभ्य संख्याशब्दानां त्रिषु लिङ्गेषु समानरूपाणि भवन्ति इति दशमः पाठः समाप्तः। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं ध्वन्याङ्कनं वीरेन्द्र रावत्, वाचनस्वरः डॉ चञ्चल झा, निर्माणसहयोगिनः कुसुमलता, निर्देशनं निर्माणं च विमलेश चौधरी, प्रस्तुतिः च CIET NCERT नवदेहली भारतम्। सद्यः भवन्तः शृण्वन्तः सप्तमी कक्षायाः संस्कृतध्वनिपाठ्यपुस्तकं दीपकं ध्वन्याङ्कनं वीरेन्द्र रावत्, वाचनस्वरः डॉ चञ्चल झा, निर्माणसहयोगिनः कुसुमलता, निर्देशनं निर्माणं च विमलेश चौधरी, प्रस्तुतिः च CIET NCERT नवदेहली भारतम्।